हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्दं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटबडुधीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव बलं स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपतः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदगात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविदो गदापाणौ दैत्ये त्वमपि गृहीतोन्नतगतो नियुद्धेन क्रीडन् गडगडरवोद्घुष्टवियता रणालोकौत्सुक्यात् निलति सुरसङ्घे धृतममुं निरुन्ध्य सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिन् तव खलु गदायां दितिभुवो गदाघादाद्भूमौ झटिति पतितायाम् अहह भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचनं महाचक्रं श्रुत्वा करभुवि दधानो रुचिषे ततः शूलं कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदुतं स्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः भवच्चक्र ज्योतिष्कनलव निपातेन विधुते ततो मायाचक्रे वितत घनरोषान्धमनसं गरिष्ठाभिः मुष्टिप्रहृदिभिः अभिघ्नन्दमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकायसोऽयं तव करसरोजप्रमथितो गलत्रक्तो वक्त्राद् अबददर्शिभिः श्लाघिदहतिः तदा त्वामुद्दाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रा सान्द्राभिः तुधिभिरन् अनुवन् अध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशगणः चक्षुषिघृतं चतुर्होतारोङ्घ्रौ सृगभिवदने चोदरयिडा ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरद गलदेशेऽप्युपसदः मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्य रोगं मे सकलमपि
पातालयपते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द